जगज्वालपालं कचत्कण्ठमालं शरच्चन्द्रपालं महादैत्यकालम् नभो नीलकायं दुरावारमायं सुपद्मासहायं भजेहं भजेहं सदाम्बोदिवासं गलत्पुष्पहासं जगत्सन्निवासं शतादित्यभासं गदाच शस्त्रं लसत् हसच्चारुवक्त्रं हसत् चारुवक्त्रं भजेहम् रमाकण्ठहारं श्रुतिव्रातसारम् जलान्तार्विहारं धराबारहारम् चिदानन्दरूपं मनोहारिरूपं धृतानेकरूपं भजेहं भजेहम् Hmm. जराजन्महीनं परानन्दपीनं समाधानलीनं सदैवानवीनं। जगज्जन्महेतुं सुरानीककेतुं दृढं विश्वसितुं भजेहं भजेहम् कृतां नायगानं खगादीशयानं विमुक्तिर्निदानं हरारातिमानं स्व back नुकूलं जगद्रुक्षमूलम् निरस्तार्थशूलं भजेऽहं भजेऽहम् समस्तामरेशं द्विरे पापकेशम् जगद्बिम्बलेशं हृदाकाशदेशं सदा दिव्यदेहं विमुक्ता किलेऽहम् सुवैकुण्ठगेहं भजेऽहं भजेऽहम् mm -hmm. सुराली बलिष्टं त्रिलोकी वरिष्ठं गुरूणां गरिष्ठं स्वरूपैकनिष्ठं सदा युद्धतीरं महावीरवीरं भवाम् बोधितीरं भजेहं भजेहम् रमावाम वामभागं तलाविष्टनागं कृता दीनयागं गताराग गम् मुनीन्द्रैः सुगीतं सुरैः सम्परितं गुणौघैरतीतं भजेऽहं भजेहं।, भजेहं। इदं यस्तु नित्यं समाधानचित्तं पटे दष्टकं कण्ठहारं मुरारे सविष्णोर्विशोकं ध्रुवं याति लोकं जराजन्मशोकं पुनर्विन्दते नो इति श्रीमत्परमहंस स्वामि ब्रह्मानन्दविरचितं श्रीहरिस्तोत्रम्